श्री परमात्मने नमः। ॐ पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन ग्रथिता पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी भगवती अष्टादशाध्यायिनी अम्ब त्वामनुसन्दधामि भगवद्गीते भगवद्वेषिणी अथ नवमोऽध्यायः राजविद्या राजगुह्या योगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षागमं धर्म्यं सुसुखं कर्तुमव्ययं ददनाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते नित्यसंसारवर्त्मनि मया तदम् इदं सर्वं जगद्व्यक्तमूर्तिना नष्टानि सर्वभूतानि न चाहं तेषु अवस्थितः भूतभृन्न न च मस्तानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्नस्तो भूतस्थो भूतमात्मभूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वभौमः तथा सर्वाणि भूतानि नष्टानि नित्यपदारय इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे राजविद्या कृष्णार्जुनसंवादे राजविद्या राजगुह्या योगो नाम नवमोऽध्यायः। ॐ भगवते वासुदेवाय नमः।